విశాఖ జిల్లా గాజువాక దుర్గానగర్లో వెలిసిన శ్రీ దుర్గాదేవి అమ్మవారి ఆలయములో ఈరోజు మహాగణపతికి పంచామృత అభిషేకములు మరియు అర్చన హారతి మొదలు కార్యక్రమాలు జరిగినవి. అలాగే స్వామివారి దర్శనము. కల్పితం బ్రహ్మాసి అవాధాతారం అవానోచ నామవశిష్యం అవపశ్చాత్త తవ పురస్త తవోత్తరాత్త తవ దక్షిణ తవ చోద్వత త్వం దేహత్రయాతీతః త్వం కాలత్రయాతీతః త్వం మూలాధారే స్థితోసి నిత్యం త్వం శక్తిత్రయాత్మకః త్వాం యోగినో ధ్యాయంతి నిత్యం త్వం బ్రహ్మా త్వం एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमं शुकदारणं ददं च वरदं नस्ते बिभ्राजं मोदकप्रियं दत्तं लम्बोदरं शूर्पशुगन्धं रक्तवाससं रक्तगन्धानुलिप्ताङ्गरक्तपुष्पैः सुपूजितं भक्तानुकम्मिनं देवं जगत्कारणस्यतम् आविर्भूतोत्सृष्यात् प्रकृते पुरुषात्मतम् दत्तं लम्बोदरं शूर्पशुगन्धं दत्तवाससं रक्तगन्धानुलिप्ताङ्गं दत्तपुष्पैः सुपूजितं भक्तानुकम्मिनं देवं जगत्कारणस्यतम् आविर्भूतं सृष्यादो प्रकृते पुरुषात्पदम् एवं ध्यांसयो नित्यं स योगी योगिनां वरः ओं नमो व्रातपतये नमो गणपतये नमः प्रमदपतये नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः आपोष्ठामयोपवहातान ऊर्जिर्दातरमहेरणाय दक्षयवशवतमोरसः तस्य मादयते अनः वसतिर्वमातरः तस्म अरङ्गमामवो यस्य क्षयाय जन्मत आपोदनीयताचनः शुद्धोतिकस्नानं समर्पयामि नमः भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः श्रीरङ्गैः विषेम देवहितं यदायुः स्वस्ति न इन्द्रो वृत्रश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्णीमहि स्वस्ति नो बृहस्पतिर्ददातु ओं शान्ति शान्ति शान्तिः ओं लं नमस्ते गणपतये ज्येष्ठान् महावस्त्रं यामि श्रेष्ठान् महावेदं यामि कालाय नमः गन्धान्धर यामि कलकर्णाय नमः पुष्पान् यामि बलवर्णाय नमः पुष्पाय स्पमृजयामि नमः सुमुखस्य दन्तस्य कपिलो गजगणकलम्बोदरश्च विक्रमविघ्नराजगणाधिपतो मगेदगणाध्यक्ष बालचन्द्रगजाननावकडदण्ड शूर्पकर्णहेरम्बस्कन्दपूर्वजा षोडशैतानि पटेक्षुमिरावृति विद्यारम्भप्रवाहे स प्रवेशे निगमे सदा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते ओं नमो व्रातपतये नमो गणपतये नमः प्रमथापतये नमस्ते अस्तु लम्बोदराय विघ्नविनाशने शिवसुताय श्रीवरदमूर्तये नमो नमः श्रीमहागणाधिपतये नमो नमः सम्पूर्णदेवदेवता प्रियत्यतेन इष्टकाम्यार्थफलसिद्ध्यर्थम् ओं सम्राजं शिवराजं श्रीर्याचनो गृहे लक्ष्मीराश्रयमुखे धयमासगं सृजामसि महागणाधिपतिदेवताभ्योन्मानन्दकर्पूर्मङ्गल शुभकरनीराजनं सन्दर्शयामि नमः जय बोलो महागणेश महाराज की जय।